उजाला लाइव, खबरों का उजाला। चैनल को लाइक और सब्सक्राइब करें और हमारी सारी महत्वपूर्ण खबरों को अपने मोबाइल पर पाएं। स्वाहा इदं अग्नये नमः। ॐ भुवः स्वाहा। ॐ गजाननाय नमः। ॐ इंद्राय स्वाहा। इंद्राय नमः। वासुदेवाय नमः स्वाहा। वासुदेवाय नमः। मातृकाय नमः स्वाहा। मातृकाय नमः। अर्धमातृकाय नमः स्वाहा। अर्धमातृकाय नमः। अग्नये स्वाहा। इदम् अग्नये नमः। ॐ भूः स्वाहा। प्रजाग्नये नमः। ॐ भुवः स्वाहा। इदमग्नये नमः। ॐ भूर्भुवः स्वः स्वाहा। इदं सोमाय नमः। ॐ अम्बे अम्बिके अम्बालिके नमामि जतिकचनः सुतकः सुभद्रिका काम्बेलवासने मा। ॐ अम्बालिकाय नमः स्वाहा। तद्वायामि ब्रह्मणा वन्दमान तदागादय यजमानो भगवतिः यजमानो वरुणे पितृपुंजमान आयुर्नमोभिः कृषेवाम्रे वरुणाय नमः स्वाहा। ॐ ब्रह्मामरारि सर्वरान्तिकारि भानुसुदे भूमिर्लोकदश्च गुरुश्च शुक्रः शनिराहुकेर्वा सर्वे ग्रह शान्तिकरा भवन्तु। सूर्यनग्रहकृतां स्वाहा। ॐ गौरी परमात्मे मेधासावित्रे विद्यादिगा देवसेना सदा स्वाहा। मातरो लोकमात्रः हृदय पश्येतः तुष्टयात्मनः कुलदेवता कुलेशसेनादिका भूता वृद्धपूजास्य षोडशः श्रीषोडशमातृका देवी नमः स्वाहा। ॐ खड्गं चक्रगदेषु चातु परिघां शूलं वसुन्दिं शिरः शङ्खं सन्ततिलिङ्गरश्रीणेनां सर्वाङ्गभूषाभृतां लीलासमद्विजमासुपादवेगां सेवी महाकालिकां यावस्तौ प्रपितव हरो कमलजो हन्तुं मधुं कैडवामं दुर्गाय नमः स्वाहा। ॐ जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा सुधा नमस्ते स्वाहा। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरणे त्र्यम्बके गौरी नारायणी नमस्ते स्वाहा। सर्वाबाधा विनिर्मुक्तो धनधान्यसुतानिता मनुष्यमत्रसादेन भविष्यति न संशय स्वाहा। रोगानुशेषान् स्वाहा। देवताभ्यां नमः स्वाहा। ॐ उमामहेश्वराभ्यां नमः स्वाहा। ॐ वाणीहिरण्यगर्भाभ्यां नमः स्वाहा। ॐ श्रीवृन्दराभ्यां नमः स्वाहा। ॐ आदिपितृचरणकमलेभ्यो नमः स्वाहा। ॐ इष्टदेवताभ्यो नमः स्वाहा। ॐ कुलदेवताभ्यो नमः स्वाहा। ॐ ग्रामदेवताभ्यो नमः स्वाहा। ॐ स्थानदेवताभ्यो नमः स्वाहा। ॐ वास्तुदेवताभ्यो नमः स्वाहा। ॐ श्रीकातन्तविदाम स्वाहा। अस्ति पुण्यतमत्र सर्वभूतोपकारकं देव्यासुकवचकोटतच्छरस्वरणं भरणभूषिता स्वाहा। ओमित्येते मातरा सर्वा सर्वयोगसमर्पिता नानावर्णसौभाग्या नानारत्नोपशोभिता स्वाहा दर्शयन्ते रथमारूढा दिव्यक्रोधसमाकुला शङ्खं चक्रं गदां शक्तिहलं च मुदलायुधं स्वाहा खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च साङ्गमायुधमुत्तमं स्वाहा दैत्यानां देहनाशाय भक्तानां भयाय च धारयन्तायुधानित्यं देवानां च हिताय वै स्वाहा। नमस्तेऽस्तु महारुद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिने स्वाहा। त्राहि मां देवी दुष्प्रेक्षे शत्रूणां भयवर्धिने प्राक्षा रक्षतु मां मन्त्रिअग्निदेवता स्वाहा। दक्षिणे वतुवाराहे नैऋत्यां खड्गधारणे प्रत्यक्षां वारुणे दुषितभाय विमर्वाहने स्वाहा। उदक्षां पातु कौमारी ईशान्यां शूलधारणे। उसी में प्रदान कर दीजिए, घी ले लीजिए अपनी तरफ करके, घी भी उसी में प्रदान कर दीजिए। ओम पूर्णाय पूर्णमदाय स्वाहा।